श्री शनि अष्टोत्तरशतनामस्तोत्रम्। ॐ शनैश्चराय नमः। ॐ शान्ताय नमः। ॐ सर्वभीष्टप्रदायिने नमः। ॐ शरण्याय नमः। ॐ वरेण्याय नमः। ॐ सर्वेशाय नमः। ॐ सौम्याय नमः। ॐ सुरवन्द्याय नमः। ॐ सुरलोकविहारिणे नमः। ॐ सुखासनोपविष्टाय नमः। ॐ सुन्दराय नमः। ॐ घनाय नमः। ॐ घनरूपाय नमः। ॐ घनाभरणधारिणे नमः। ॐ घनसारविलेपाय नमः। ॐ खद्योताय नमः। ॐ मन्दाय नमः। ॐ मन्दचेष्टाय नमः। ॐ महनीयगुणात्मने नमः। ॐ मर्त्यपावनपदाय नमः। ॐ महेशाय नमः। ॐ छायापुत्राय नमः। ॐ शर्वाय नमः। ॐ शरतूणीरधारिणे नमः। ॐ चरस्थिरस्वभावाय नमः। ॐ चञ्चलाय नमः। ॐ नीलवर्णाय नमः। ॐ नित्याय नमः। ॐ नीलाञ्जननिभाय नमः। ॐ नीलाम्बरविभूषाय नमः। ॐ निश्चलाय नमः। ॐ वेद्याय नमः। ॐ विधिरूपाय नमः। ॐ विरोधाधारभूमये नमः। ॐ भेदास्पदस्वभावाय नमः। ॐ वज्रदेहाय नमः। ॐ वैराग्यदाय नमः। ॐ वीराय नमः। ॐ वीतरोगभयाय नमः। ॐ विपत्परम्परेशाय नमः। ॐ विश्ववन्द्याय नमः। ॐ गृध्नवाहाय नमः। ॐ गूढाय नमः। ॐ कूर्माङ्गाय नमः। ॐ कुरूपिणे नमः। ॐ कुत्सिताय नमः। ॐ गुणाढ्याय नमः। ॐ गोचराय नमः। ॐ अविद्यामूलनाशाय नमः। ॐ विद्याविद्यास्वरूपिणे नमः। ॐ आयुष्यकारणाय नमः। ॐ आपदुद्धर्त्रे नमः। ॐ विष्णुभक्ताय नमः। ॐ वशिसे नमः। ॐ विविधागमवेदिने नमः। ॐ विधिस्तुत्याय नमः। ॐ वन्द्याय नमः। ॐ विरूपाक्षाय नमः। ॐ वरिष्ठाय नमः। ॐ गरिष्ठाय नमः। ॐ वज्राङ्कुशधराय नमः। ॐ वरदाभयहस्ताय नमः। ॐ वामनाय नमः। ॐ ज्येष्ठापत्नीसमेताय नमः। ॐ श्रेष्ठाय नमः। ॐ मितभाषिणे नमः। ॐ कष्टौघनाशकाय नमः। ॐ पुष्टिदाय नमः। ॐ स्तुत्याय नमः। ॐ स्तोत्रगम्याय नमः। ॐ भक्तिवश्याय नमः। ॐ भानवे नमः। ॐ भानुपुत्राय नमः। ॐ भव्याय नमः। ॐ पावनाय नमः। ॐ धनुर्मण्डलसंस्थाय नमः। ॐ धनदाय नमः। ॐ धनुष्मते नमः। ॐ तनुप्रकाशदेहाय नमः। ॐ तामसाय नमः। ॐ अशेषजनवन्द्याय नमः। ॐ विशेषफलदायिने नमः। ॐ वशीकृतजनेशाय नमः। ॐ पशूनां पतये नमः। ॐ खेचराय नमः। ॐ खगेशाय नमः। ॐ घननीलाम्बराय नमः। ॐ काठिन्यमानसाय नमः। ॐ आर्यगणस्तुत्याय नमः। ॐ नीलच्छत्राय नमः। ॐ नित्याय नमः। ॐ निर्गुणाय नमः। ॐ गुणात्मने नमः। ॐ निरामयाय नमः। ॐ निन्द्याय नमः। ॐ वन्दनीयाय नमः। ॐ धीराय नमः। ॐ दिव्यदेहाय नमः। ॐ दीनार्तिहरणाय नमः। ॐ दैन्यनाशकराय नमः। ॐ आर्यजनगण्याय नमः। ॐ क्रूराय नमः। ॐ क्रूरचेष्टाय नमः। ॐ कामक्रोधकराय नमः। ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः। ॐ परिपोषितभक्ताय नमः। ॐ परभीतिहराय नमः। ॐ भक्तसङ्घमनोभीष्टफलदाय नमः।